नित्यानमद्विधि शिवादिकिरीटकोटिः प्रत्युक्तदीप्तनवरत्नमःप्ररोहै नीराजनाविधिमुदारमुपाददानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये लक्ष्मीमहीतदनुरूपनीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये विष्णो पदे परमयित्युदितप्रशंसौ यौ मद्भवुत्स इति भोग्यतयाप्युपातौ भूयस्तदेति तव पाणितलप्रतिष्ठौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये पार्थाय तत्सदृशसारथिनात्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये मन्मूर्तिकालियफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये अम्लानहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तव एतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये।